श्रीहरिध्यानाष्टकम् वन्दे कान्ततनुं प्रशान्तवदनं वन्दे सुचक्रेक्षणं वन्दे मेघनिभं महाम्बुजकरं वन्दे पदालक्तकं वन्दे कोटिरविद्युतिधृतिहरं वन्दे सुवर्णान्वितं वन्दे नीलकलेवरं स्मितहसं वन्दे सदा श्रीहरिं वन्दे श्रोणतटे सुपेतवसनं वन्दे महाकौस्तुभं वन्दे शीर्षपटे सुरम्यमुकुटं वन्दे लसन्मौक्तिकं वन्दे कङ्कणराजितं करयुगे वन्दे तिभूषोज्ज्वलं वन्दे सुन्दरभागभागतिलकं वन्दे सदा श्रीहरिं वन्दे चक्रकरं करे कमलिनं वन्दे गदाधारिणं वन्दे शङ्खधरं शमन्तककरं वन्दे विलासायलं वन्दे सागरकन्यकापतिमणिं वन्दे जगत्स्वामिनं वन्दे सत्त्वमयं विहङ्गगमनं वन्दे सदा श्रीहरिं वन्दे विश्वपतिं सुरेश्वरपतिं वन्दे धरित्रीपतिं वन्दे लोकपतिं सुदर्शनपतिं वन्दे मराणां पतिं वन्दे शङ्खपतिं गदावरपतिं वन्दे ग्रहाणां पतिं वन्दे तार्क्ष्यपतिं चतुर्युगपतिं वन्दे सदा श्रीहरिं वन्दे ब्रह्मपतिं महेश्वरपतिं वन्देऽखिलानां पतिं वन्दे शार्ङ्गपतिं विकर्तनपतिं वन्दे प्रजानां पतिं वन्दे यज्ञपतिं च कौस्तुभपतिं वन्दे मुनीनां पतिं वन्दे भक्तपतिं स्वर्णपतिं वन्दे सदा श्रीहरिं वन्दे सर्वगुणेश्वरं सुरवरं वन्दे त्रिलोकेश्वरं वन्दे पापविघातकं रिपुहरं वन्दे शुभायत्तनं वन्दे साधुपतिं चराचरपतिं वन्दे जनानां पतिं वन्दे गोलकधामनाथनिशं वन्दे सदा श्रीहरिं वन्दे श्रीजगदीश्वरं सिद्धिधरं वन्दे च धर्मद्रुमं वन्दे दैत्यनिशोधनं कलिहरं वन्दे कृपाकारकं वन्दे कालकरालदण्डदहकं वन्दे सुमुक्तिप्रदं वन्दे सर्वसुखास्पदं सुरगुरुं वन्दे सदा श्रीहरिं वन्दे न्याययशोधिपं दुरितहं वन्दे दयादायकं वन्दे जन्महरं कुनीतिदमनं वन्दे सुकामप्रदं वन्दे भक्तविनोदनं मुनिनुतं वन्दे प्रजारञ्जकं वन्दे स्नाथपतिं दरिद्रनृपतिं वन्दे सदा श्रीहरिं श्रीहरिशरणाष्टकम् ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपे स्तुतेरपि विभासि यतस्त्वमेकस् तस्मात्त्वमेव शरणं मम शङ्खपाणि नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा संहृष्यते न किल कोऽपि सहायको मे तस्मात्त्वमेव शरणं मम शङ्खपाणि नोपासिता मदमपास्य मया महान्तस्तीर्थानि चास्ति कधिया न हि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात्त्वमेव शरणं मम शङ्खपाणि दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च परहस्तगतं सदैव तस्मात्त्वमेव शरणं मम शङ्खपाणि पूर्वं कृतानि दुरितानि मया तु यानि स्मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणं मम शङ्खपाणि
दुःखम जरा जननजं विविधाश्च रोगाः काकश्वसूकरजनिर्निजये च पातः त्वद्विस्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम शङ्खपाणे नीचोऽपि पापवलितोऽपि विनिदन्दितोऽपि ब्रूयात्तवाहमिति यस्तु कैलेकवारं तम यच्छसीष निजलोकमिति व्रतमते तस्मात् त्वमेव शरणं मम शङ्खपाणे वेदेषु धर्मवचनेषु तथागमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गतितस्त्वमेव तस्मात् त्वमेव शरणं मम शङ्खपाणे वन्दे कान्ततनुं प्रशान्तवदनं वन्दे सुचक्रेक्षणं वन्दे मेघनिभं महाम्बुजकरं वन्दे पदालक्तकं वन्दे कोटिरविद्युतिधृतिहरं वन्दे सुवर्णान्वितं वन्दे नीलकलेवरं स्मितहसं वन्दे सदा श्रीहरिं वन्दे श्रोणतटे सुपेतवसनं वन्दे महाकौस्तुभं वन्दे शीर्षपटे सुरम्यमुकुटं वन्दे लसन्मौक्तिकं वन्दे कङ्कणराजितं करयुगे वन्दे तिभूषोज्ज्वलं वन्दे सुन्दरभागभागतिलकं वन्दे सदा श्रीहरिं वन्दे चक्रकरं करे कमलिनं वन्दे गदाधारिणं वन्दे शङ्खधरं शमन्तककरं वन्दे विलासायलं वन्दे सागरकन्यकापतिमणिं वन्दे जगतस्वामिनं वन्दे सत्त्वमयं विहङ्गगमनं वन्दे सदा श्रीहरिं वन्दे विश्वपतिं सुरेश्वरपतिं वन्दे धरित्रीपतिं वन्दे लोकपतिं सुदर्शनपतिं वन्दे मराणां पतिं वन्दे शङ्खपतिं गदावरपतिं वन्दे ग्रहाणां पतिं वन्दे तार्क्ष्यपतिं चतुर्युगपतिं वन्दे सदा श्रीहरिं वन्दे ब्रह्मपतिं महेश्वरपतिं वन्देऽखिलानां पतिं वन्दे शार्ङ्गपतिं विकर्तनपतिं वन्दे प्रजानां पतिं वन्दे यज्ञपतिं च कौस्तुभपतिं वन्दे मुनीनां पतिं वन्दे भक्तपतिं स्वर्णपतिं वन्दे सदा श्रीहरिं वन्दे सर्वगुणेश्वरं सुरवरं वन्दे त्रिलोकेश्वरं वन्दे पापविघातकं रिपुहरं वन्दे शुभायत्तनं वन्दे साधुपतिं चराचरपतिं वन्दे जनानां पतिं वन्दे गोलकधामनाथनिशं वन्दे सदा श्रीहरिं वन्दे श्रीजगदीश्वरं स्थितिधरं वन्दे च धर्मद्रुमं वन्दे दैत्यनिशोधनं कलिहरं वन्दे कृपाकारकं वन्दे कालकरालदण्डदहकं वन्दे सुमुक्तिप्रदं वन्दे सर्वसुखास्पदं सुरगुरुं वन्दे सदा श्रीहरिं वन्दे न्याययशोधिपं दुरितहं वन्दे दयादायकं वन्दे जन्महरं कुनीतिदमनं वन्दे सुकामप्रदं वन्दे भक्तविनोदनं मुनिनुतं वन्दे प्रजारञ्जकं वन्दे स्नाथपतिं दरिद्रनृपतिं वन्दे सदा श्रीहरिं श्रीहरिशरणाष्टकम् ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपे स्तुतेरपि विभासि यतस्त्वमेकस्तस्मात् त्वमेव शरणं मम शङ्खपाणि नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा संहृष्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम शङ्खपाणि नोपासिता मदमपास्य मया महान्तस्
तीर्थानि चास्ति कधिया नहि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम शङ्खपाणि दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च परहस्तगतं सदैव तस्मात् त्वमेव शरणं मम शङ्खपाणि पूर्वं कृतानि दुरितानि मया तु यानि स्मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणं मम शङ्खपाणि दुःखं जरा जननजं विविधाश्च रोगाः काकश्वसूकरजनिर्निजये च पातः त्वद्विस्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम शङ्खपाणि नीचोऽपि पापवलितोऽपि विनिदन्दितोऽपि ब्रूयात्तवाहमिति यस्तु कैलेकवारं तं यच्च शीर्ष निजलोकमिति व्रतं ते तस्मात् त्वमेव शरणं मम शङ्खपाणि वेदेषु धर्मवचनेषु तथागमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गतितस्त्वमेव तस्मात् त्वमेव शरणं मम शङ्खपाणि वन्दे कान्ततनुं प्रशान्तवदनं वन्दे सुचक्रेक्षणं वन्दे मेघनिभं महाम्बुजकरं वन्दे पदालक्तकं वन्दे कोटिरविद्युतिधृतिहरं वन्दे सुवर्णान्वितं वन्दे नीलकलेवरं स्मितहसं वन्दे सदा श्रीहरिं वन्दे श्रोणतटे सुपेतवसनं वन्दे महाकौस्तुभं वन्दे शीर्षपटे सुरम्यमुकुटं वन्दे लसन्मौक्तिकं वन्दे कंकणराजितं करयुगे वन्देतिभूषोज्ज्वलं वन्दे सुन्दरभागभागतिलकं वन्दे सदा श्रीहरिं वन्दे चक्रकरं करे कमलिनं वन्दे गदाधारिणं वन्दे शङ्खधरं शमन्तककरं वन्दे विलासायलं वन्दे सागरकन्यकापतिमणिं वन्दे जगतस्वामिनं वन्दे सत्त्वमयं विहङ्गगमनं वन्दे सदा श्रीहरिं वन्दे विश्वपतिं सुरेश्वरपतिं वन्दे धरित्रीपतिं वन्दे लोकपतिं सुदर्शनपतिं वन्दे मराणां पतिं वन्दे शङ्खपतिं गदावरपतिं वन्दे ग्रहाणां पतिं वन्दे तार्क्ष्यपतिं चतुर्युगपतिं वन्दे सदा श्रीहरिं वन्दे ब्रह्मपतिं महेश्वरपतिं वन्देऽखिलानां पतिं वन्दे शार्ङ्गपतिं विकर्तनपतिं वन्दे प्रजानां पतिं वन्दे यज्ञपतिं च कौस्तुभपतिं वन्दे मुनीनां पतिं वन्दे भक्तपतिं स्वर्णपतिं वन्दे सदा श्रीहरिं वन्दे सर्वगुणेश्वरं सुरवरं वन्दे त्रिलोकेश्वरं वन्दे पापविघातकं रिपुहरं वन्दे शुभायत्तनं वन्दे साधुपतिं चराचरपतिं वन्दे जनानां पतिं वन्दे गोलकधामनाथनिशं वन्दे सदा श्रीहरिं वन्दे श्रीजगदीश्वरं स्थितिधरं वन्दे च धर्मद्रुमं वन्दे दैत्यनिशोधनं कलिहरं वन्दे कृपाकारकं वन्दे कालकरालदण्डदहकं वन्दे सुमुक्तिप्रदं वन्दे सर्वसुखास्पदं सुरगुरुं वन्दे सदा श्रीहरिं वन्दे न्याययशोधिपं दुरितहं वन्दे दयादायकं वन्दे जन्महरं कुनीतिदमनं वन्दे सुकामप्रदं वन्दे भक्तविनोदनं मुनिनुतं वन्दे प्रजारञ्जकं
वन्दे स्नाथपतिं दरिद्रनृपतिं वन्दे सदा श्रीहरिं। श्रीहरिशरणाष्टकम् ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपे स्तुतेरपि विभासि यतस्त्वमेकस्तस्मात्त्वमेव शरणं मम शङ्खपाणि। नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा संहृष्यते न किल कोऽपि सहायको मे तस्मात्त्वमेव शरणं मम शङ्खपाणि। नोपासिता मदमपास्य मया महान्तस्तीर्थानि चास्ति कधिया न हि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात्त्वमेव शरणं मम शङ्खपाणि। दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च परहस्तगतं सदैव तस्मात्त्वमेव शरणं मम शङ्खपाणि। पूर्वं कृतानि दुरितानि मया तु यानि स्मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात्त्वमेव शरणं मम शङ्खपाणि। दुःखं जरा जननजं विविधाश्च रोगाः काकश्वसूकरजनिर्निजये च पातः त्वद्विस्मृतेः फलमिदं विततं हि लोके तस्मात्त्वमेव शरणं मम शङ्खपाणि। नीचोऽपि पापवलितोऽपि विनिदन्दितोऽपि ब्रूयात्तवाहमिति यस्तु कैलेकवारं तं यच्छसीष निजलोकमिति व्रतं ते तस्मात्त्वमेव शरणं मम शङ्खपाणि। वेदेषु धर्मवचनेषु तथागमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गतितस्त्वमेव तस्मात्त्वमेव शरणं मम शङ्खपाणि। वन्दे कान्ततनुं प्रशान्तवदनं वन्दे सुचक्रेक्षणं वन्दे मेघनिभं महाम्बुजकरं वन्दे पदालक्तकं वन्दे कोटिरविद्युतिधृतिहरं वन्दे सुवर्णान्वितं वन्दे नीलकलेवरं स्मितहसं वन्दे सदा श्रीहरिं। वन्दे श्रोणितटे सुपेतवसनं वन्दे महाकौस्तुभं वन्दे शीर्षपटे सुरम्यमुकुटं वन्दे लसन्मौक्तिकं वन्दे कङ्कणराजितं करयुगे वन्देतिभूषोज्ज्वलं वन्दे सुन्दरभागभागतिलकं वन्दे सदा श्रीहरिं। वन्दे चक्रकरं करे कमलिनं वन्दे गदाधारिणं वन्दे शङ्खधरं शमन्तककरं वन्दे विलासायलं वन्दे सागरकन्यकापतिमणिं वन्दे जगतस्वामिनं वन्दे सत्त्वमयं विहङ्गगमनं वन्दे सदा श्रीहरिं। वन्दे विश्वपतिं सुरेश्वरपतिं वन्दे धरित्रीपतिं वन्दे लोकपतिं सुदर्शनपतिं वन्दे मराणां पतिं वन्दे शङ्खपतिं गदावरपतिं वन्दे ग्रहाणां पतिं वन्दे तार्क्ष्यपतिं चतुर्युगपतिं वन्दे सदा श्रीहरिं। वन्दे ब्रह्मपतिं महेश्वरपतिं वन्देऽखिलानां पतिं वन्दे शार्ङ्गपतिं विकर्तनपतिं वन्दे प्रजानां पतिं वन्दे यज्ञपतिं च कौस्तुभपतिं वन्दे मुनीनां पतिं वन्दे भक्तपतिं स्वर्णपतिं वन्दे सदा श्रीहरिं। वन्दे सर्वगुणेश्वरं सुरवरं वन्दे त्रिलोकेश्वरं वन्दे पापविघातकं रिपुहरं वन्दे शुभायत्तनं वन्दे साधुपतिं चराचरपतिं वन्दे जनानां पतिं
वन्दे गोलकधामनाथनिशं वन्दे सदा श्रीहरिं वन्दे श्रीजगदीश्वरं स्थितिधरं वन्दे च धर्मद्रुमं वन्दे दैत्यनिशोधनं कलिहरं वन्दे कृपाकारकं वन्दे कालकरालदण्डदहकं वन्दे सुमुक्तिप्रदं वन्दे सर्वसुखास्पदं सुरगुरुं वन्दे सदा श्रीहरिं वन्दे न्याययशोधिपं दुरितहं वन्दे दयादायकं वन्दे जन्महरं पुनीतिदमनं वन्दे सुकामप्रदं वन्दे भक्तविनोदनं मुनिनुतं वन्दे प्रजारञ्जकं वन्दे स्नाथपतिं दरिद्रनृपतिं वन्दे सदा श्रीहरिं श्रीहरिशरणाष्टकम् ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपे स्तुतेरपि विभासि यतस्त्वमेकस् तस्मात्त्वमेव शरणं मम शङ्खपाणि नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा संहृष्यते न किल कोऽपि सहायको मे तस्मात्त्वमेव शरणं मम शङ्खपाणि नोपासिता मदमपास्य मया महान्तस् तीर्थानि चास्ति कधिया न हि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात्त्वमेव शरणं मम शङ्खपाणि दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च परहस्तगतं सदैव तस्मात्त्वमेव शरणं मम शङ्खपाणि पूर्वं कृतानि दुरितानि मया तु यानि स्मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात्त्वमेव शरणं मम शङ्खपाणि दुःखं जरा जननजं विविधाश्च रोगाः काकश्वसूकरजनिर्निजये च पातः त्वद्विस्मृतेः फलमिदं विततं हि लोके तस्मात्त्वमेव शरणं मम शङ्खपाणि नीचोऽपि पापवलितोऽपि विनिदन्दितोऽपि ब्रूयात्तवाहमिति यस्तु कैलेकवारं तम यच्च शीर्ष निजलोकमिति व्रतमते तस्मात्त्वमेव शरणं मम शङ्खपाणि वेदेषु धर्मवचनेषु तथा गमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गतितस्त्वमेव तस्मात्त्वमेव शरणं मम शङ्खपाणि वन्दे कान्ततनुं प्रशान्तवदनं वन्दे सुचक्रेक्षणं वन्दे मेघनिभं महाम्बुजकरं वन्दे पदालक्तकं वन्दे कोटिरविद्युतिधृतिहरं वन्दे सुवर्णान्वितं वन्दे नीलकलेवरं स्मितहसं वन्दे सदा श्रीहरिं वन्दे श्रोणितटे सुपेतवसनं वन्दे महाकौस्तुभं वन्दे शीर्षपटे सुरम्यमुकुटं वन्दे लसन्मौक्तिकं वन्दे कंकणराजितं करयुगे वन्देतिभूषोज्ज्वलं वन्दे सुन्दरभागभागतिलकं वन्दे सदा श्रीहरिं वन्दे चक्रकरं करे कमलिनं वन्दे गदाधारिणं वन्दे शङ्खधरं शमन्तककरं वन्दे विलासायलं वन्दे सागरकन्यकापतिमणिं वन्दे जगतस्वामिनं वन्दे सत्त्वमयं विहङ्गगमनं वन्दे सदा श्रीहरिं वन्दे विश्वपतिं वन्दे धरित्रीपतिं वन्दे लोकपतिं सुदर्शनपतिं वन्दे मराणां पतिं वन्दे शङ्खपतिं गदावरपतिं वन्दे ग्रहाणां पतिं वन्दे तार्क्ष्यपतिं चतुर्युगपतिं
वन्दे सदा श्रीहरिं वन्दे ब्रह्मपतिं महेश्वरपतिं वन्देऽखिलानां पतिं वन्दे शार्ङ्गपतिं विकर्तनपतिं वन्दे प्रजानां पतिं वन्दे यज्ञपतिं च कौस्तुभपतिं वन्दे मुनीनां पतिं वन्दे भक्तपतिं स्वार्णपतिं वन्दे सदा श्रीहरिं वन्दे सर्वगुणेश्वरं सुरवरं वन्दे त्रिलोकेश्वरं वन्दे पापविघातकं रिपुहरं वन्दे शुभायत्तनं वन्दे साधुपतिं चराचरपतिं वन्दे जनानां पतिं वन्दे गोलकधामनाथनिशं वन्दे सदा श्रीहरिं वन्दे श्रीजगदीश्वरं स्थितिधरं वन्दे च धर्मद्रुमं वन्दे दैत्यनिशोधनं कलिहरं वन्दे कृपाकारकं वन्दे कालकरालदण्डदहकं वन्दे सुमुक्तिप्रदं वन्दे सर्वसुखास्पदं सुरगुरुं वन्दे सदा श्रीहरिं वन्दे न्याययशोधिपं दुरितहं वन्दे दयादायकं वन्दे जन्महरं कुनीतिदमनं वन्दे सुकामप्रदं वन्दे भक्तविनोदनं मुनिनुतं वन्दे प्रजारञ्जकं वन्दे स्नाथपतिं दरिद्रनृपतिं वन्दे सदा श्रीहरिं श्रीहरिशरणाष्टकम् ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपे स्तुतेरपि विभासि यतस्त्वमेकस् तस्मात्त्वमेव शरणं मम शङ्खपाणि नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा संहृष्यते न किल कोऽपि सहायको मे तस्मात्त्वमेव शरणं मम शङ्खपाणि नोपासिता मदमपास्य मया महान्तस्तीर्थानि चास्ति कधिया न हि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात्त्वमेव शरणं मम शङ्खपाणि दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च परहस्तगतं सदैव तस्मात्त्वमेव शरणं मम शङ्खपाणि पूर्वं कृतानि दुरितानि मया तु यानि स्मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात्त्वमेव शरणं मम शङ्खपाणि दुःखं जरा जननजं विविधाश्च रोगाः काकश्वसूकरजनिर्निजये च पातः त्वद्विस्मृतेः फलमिदं विततं हि लोके तस्मात्त्वमेव शरणं मम शङ्खपाणि नीचोऽपि पापवलितोऽपि विनिदन्दितोऽपि ब्रूयात्तवाहमिति यस्तु कैलेकवारं तम यच्च शीर्ष निजलोकमिति व्रतमते तस्मात्त्वमेव शरणं मम शङ्खपाणि वेदेषु धर्मवचनेषु तथागमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गतितस्त्वमेव तस्मात्त्वमेव शरणं मम शङ्खपाणि वन्दे कान्ततनुं प्रशान्तवदनं वन्दे सुचक्रेक्षणं वन्दे मेघनिभं महाम्बुजकरं वन्दे पदालक्तकं वन्दे कोटिरविद्युतिधृतिहरं वन्दे सुवर्णान्वितं वन्दे नीलकलेवरं स्मितहसं वन्दे सदा श्रीहरिं वन्दे श्रोणितटे सुपेतवसनं वन्दे महाकौस्तुभं वन्दे शीर्षपटे सुरम्यमुकुटं वन्दे लसन्मौक्तिकं वन्दे कङ्कणराजितं करयुगे वन्दे तिभूषोज्ज्वलं वन्दे सुन्दरभागभागतिलकं वन्दे सदा श्रीहरिं
वन्दे चक्रकरं करे कमलिनं वन्दे गदाधारिणं वन्दे शङ्खधरं शमन्तककरं वन्दे विलासायलं वन्दे सागरकन्यकापतिमणिं वन्दे जगतस्वामिनं वन्दे सत्त्वमयं विहङ्गगमनं वन्दे सदा श्रीहरिं वन्दे विश्वपतिं सुरेश्वरपतिं वन्दे धरित्रीपतिं वन्दे लोकपतिं सुदर्शनपतिं वन्दे मराणां पतिं वन्दे शङ्खपतिं गदावरपतिं वन्दे ग्रहाणां पतिं वन्दे तार्क्ष्यपतिं चतुर्युगपतिं वन्दे सदा श्रीहरिं वन्दे ब्रह्मपतिं महेश्वरपतिं वन्देऽखिलानां पतिं वन्दे शार्ङ्गपतिं विकर्तनपतिं वन्दे प्रजानां पतिं वन्दे यज्ञपतिं च कौस्तुभपतिं वन्दे मुनीनां पतिं वन्दे भक्तपतिं स्वर्णपतिं वन्दे सदा श्रीहरिं वन्दे सर्वगुणेश्वरं सुरवरं वन्दे त्रिलोकेश्वरं वन्दे पापविघातकं रिपुहरं वन्दे शुभायत्तनं वन्दे साधुपतिं चराचरपतिं वन्दे जनानां पतिं वन्दे गोलकधामनाथनिशं वन्दे सदा श्रीहरिं वन्दे श्रीजगदीश्वरं स्थितिधरं वन्दे च धर्मद्रुमं वन्दे दैत्यनिशोधनं कलिहरं वन्दे कृपाकारकं वन्दे कालकरालदण्डदहकं वन्दे सुमुक्तिप्रदं वन्दे सर्वसुखास्पदं सुरगुरुं वन्दे सदा श्रीहरिं वन्दे न्याययशोधिपं दुरितहं वन्दे दयादायकं वन्दे जन्महरं कुनीतिदमनं वन्दे सुकामप्रदं वन्दे भक्तविनोदनं मुनिनुतं वन्दे प्रजारञ्जकं वन्दे स्नाथपतिं दरिद्रनृपतिं वन्दे सदा श्रीहरिं श्रीहरिशरणाष्टकम् ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपे स्तुतेरपि विभासि यतस्त्वमेकस् तस्मात्त्वमेव शरणं मम शङ्खपाणि नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा संहृष्यते न किल कोऽपि सहायको मे तस्मात्त्वमेव शरणं मम शङ्खपाणि नोपासिता मदमपास्य मया महान्तस्तीर्थानि चास्ति कधिया न हि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात्त्वमेव शरणं मम शङ्खपाणि दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च परहस्तगतं सदैव तस्मात्त्वमेव शरणं मम शङ्खपाणि पूर्वं कृतानि दुरितानि मया तु यानि स्मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात्त्वमेव शरणं मम शङ्खपाणि दुःखं जरा जननजं विविधाश्च रोगाः काकश्वसूकरजनिर्निजये च पातः त्वद्विस्मृतेः फलमिदं विततं हि लोके तस्मात्त्वमेव शरणं मम शङ्खपाणि नीचोऽपि पापवलितोऽपि विनिदन्दितोऽपि ब्रूयात्तवाहमिति यस्तु कैलेकवारं तम यच्च शीर्ष निजलोकमिति व्रतमते तस्मात्त्वमेव शरणं मम शङ्खपाणि वेदेषु धर्मवचनेषु तथागमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गतितस्त्वमेव तस्मात्त्वमेव शरणं मम शङ्खपाणि वन्दे कान्ततनुं प्रशान्तवदनं वन्दे सुचक्रेक्षणं
वन्दे मेघनिभं महाम्बुजकरं वन्दे पदालक्तकं वन्दे कोटिरविद्युतिधृतिहरं वन्दे सुवर्णान्वितं वन्दे नीलकलेवरं स्मितहसं वन्दे सदा श्रीहरिं वन्दे श्रोणतटे सुपेतवसनं वन्दे महाकौस्तुभं वन्दे शीर्षपटे सुरम्यमुकुटं वन्दे लसन्मौक्तिकं वन्दे कङ्कणराजितं करयुगे वन्दे तिभूषोज्ज्वलं वन्दे सुन्दरभागभागतिलकं वन्दे सदा श्रीहरिं वन्दे चक्रकरं करे कमलिनं वन्दे गदाधारिणं वन्दे शङ्खधरं शमन्तककरं वन्दे विलासायलं वन्दे सागरकन्यकापतिमणिं वन्दे जगत्स्वामिनं वन्दे सत्त्वमयं विहङ्गगमनं वन्दे सदा श्रीहरिं वन्दे विश्वपतिं सुरेश्वरपतिं वन्दे धरित्रीपतिं वन्दे लोकपतिं सुदर्शनपतिं वन्दे मराणां पतिं वन्दे शङ्खपतिं गदावरपतिं वन्दे ग्रहाणां पतिं वन्दे तार्क्ष्यपतिं चतुर्युगपतिं वन्दे सदा श्रीहरिं वन्दे ब्रह्मपतिं महेश्वरपतिं वन्देऽखिलानां पतिं वन्दे शार्ङ्गपतिं विकर्तनपतिं वन्दे प्रजानां पतिं वन्दे यज्ञपतिं च कौस्तुभपतिं वन्दे मुनीनां पतिं वन्दे भक्तपतिं स्वर्णपतिं वन्दे सदा श्रीहरिं वन्दे सर्वगुणेश्वरं सुरवरं वन्दे त्रिलोकेश्वरं वन्दे पापविघातकं रिपुहरं वन्दे शुभायत्तनं वन्दे साधुपतिं चराचरपतिं वन्दे जनानां पतिं वन्दे गोलकधामनाथनिशं वन्दे सदा श्रीहरिं वन्दे श्रीजगदीश्वरं स्थितिधरं वन्दे च धर्मद्रुमं वन्दे दैत्यनिशोधनं कलिहरं वन्दे कृपाकारकं वन्दे कालकरालदण्डदहकं वन्दे सुमुक्तिप्रदं वन्दे सर्वसुखास्पदं सुरगुरुं वन्दे सदा श्रीहरिं वन्दे न्याययशोधिपं दुरितहं वन्दे दयादायकं वन्दे जन्महरं कुनीतिदमनं वन्दे सुकामप्रदं वन्दे भक्तविनोदनं मुनिनुतं वन्दे प्रजारञ्जकं वन्दे स्नाथपतिं दरिद्रनृपतिं वन्दे सदा श्रीहरिं श्रीहरिशरणाष्टकम् ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपे स्तुतेरपि विभासि यतस्त्वमेकस्तस्मात्त्वमेव शरणं मम शङ्खपाणि नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा संहृष्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम शङ्खपाणि नोपासिता मदमपास्य मया महान्तस्तीर्थानि चास्ति कधिया न हि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम शङ्खपाणि दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च परहस्तगतं सदैव तस्मात् त्वमेव शरणं मम शङ्खपाणि पूर्वं कृतानि दुरितानि मया तु यानि स्मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणं मम शङ्खपाणि दुःखं जरा जननजं विविधाश्च रोगाः काकश्वसूकरजनिर्निजये च पातः त्वद्विस्मृतेः फलमिदं विततं हि लोके
तस्मात्त्वमेव शरणं मम शङ्खपाणे नीचोऽपि पापवलितोऽपि विनिदन्दितोऽपि ब्रूयात्तवाहमिति यस्तु कलेकवारं तम यच्छसीष निजलोकमिति व्रतमते तस्मात्त्वमेव शरणं मम शङ्खपाणे वेदेषु धर्मवचनेषु तथागमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गतितस्त्वमेव तस्मात्त्वमेव शरणं मम शङ्खपाणे वन्दे कान्ततनुं प्रशान्तवदनं वन्दे सुचक्रेक्षणं वन्दे मेघनिभं महाम्बुजकरं वन्दे पदालक्तकं वन्दे कोटिरविद्युतिधृतिहरं वन्दे सुवर्णान्वितं वन्दे नीलकलेवरं स्मितहसं वन्दे सदा श्रीहरिं वन्दे श्रोणतटे सुपेतवसनं वन्दे महाकौस्तुभं वन्दे शीर्षपटे सुरम्यमुकुटं वन्दे लसन्मौक्तिकं वन्दे कङ्कणराजितं करयुगे वन्देतिभूषोज्ज्वलं वन्दे सुन्दरभागभागतिलकं वन्दे सदा श्रीहरिं वन्दे चक्रकरं करे कमलिनं वन्दे गदाधारिणं वन्दे शङ्खधरं शमन्तककरं वन्दे विलासायलं वन्दे सागरकन्यकापतिमणिं वन्दे जगतस्वामिनं वन्दे सत्त्वमयं विहङ्गगमनं वन्दे सदा श्रीहरिं वन्दे विश्वपतिं सुरेश्वरपतिं वन्दे धरित्रीपतिं वन्दे लोकपतिं सुदर्शनपतिं वन्दे मराणां पतिं वन्दे शङ्खपतिं गदावरपतिं वन्दे ग्रहाणां पतिं वन्दे तार्क्ष्यपतिं चतुर्युगपतिं वन्दे सदा श्रीहरिं वन्दे ब्रह्मपतिं महेश्वरपतिं वन्देऽखिलानां पतिं वन्दे शार्ङ्गपतिं विकर्तनपतिं वन्दे प्रजानां पतिं वन्दे यज्ञपतिं च कौस्तुभपतिं वन्दे मुनीनां पतिं वन्दे भक्तपतिं स्वर्णपतिं वन्दे सदा श्रीहरिं वन्दे सर्वगुणेश्वरं सुरवरं वन्दे त्रिलोकेश्वरं वन्दे पापविघातकं रिपुहरं वन्दे शुभायत्तनं वन्दे साधुपतिं चराचरपतिं वन्दे जनानां पतिं वन्दे गोलकधामनाथनिशं वन्दे सदा श्रीहरिं वन्दे श्रीजगदीश्वरं स्थितिधरं वन्दे च धर्मद्रुमं वन्दे दैत्यनिशोधनं कलिहरं वन्दे कृपाकारकं वन्दे कालकरालदण्डदहकं वन्दे सुमुक्तिप्रदं वन्दे सर्वसुखास्पदं सुरगुरुं वन्दे सदा श्रीहरिं वन्दे न्याययशोधिपं दुरितहं वन्दे दयादायकं वन्दे जन्महरं कुनीतिदमनं वन्दे सुकामप्रदं वन्दे भक्तविनोदनं मुनिनुतं वन्दे प्रजारञ्जकं वन्दे स्नाथपतिं दरिद्रनृपतिं वन्दे सदा श्रीहरिं श्रीहरिशरणाष्टकं ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपे स्तुतेरपि विभासि यतस्त्वमेकस्तस्मात्त्वमेव शरणं मम शङ्खपाणि नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा संहृष्यते न किल कोऽपि सहायको मे तस्मात्त्वमेव शरणं मम शङ्खपाणि नोपासिता मदमपास्य मया महान्तस्तीर्थानि चास्ति कधिया न हि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात्त्वमेव शरणं मम शङ्खपाणि
दुर्वासना मम सदा परिकर्षयन्ति चित्तम शरीरमपि रोगगणा दहन्ति संजीवनं च परहस्तगतं सदैव तस्मात् त्वमेव शरणं मम शङ्खपाणि पूर्वं कृतानि दुरितानि मया तु यानि स्मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणं मम शङ्खपाणि दुःखम जरा जननजं विविधाश्च रोगाः काकश्वसूकरजनिर्निजये च पातः त्वद्विस्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम शङ्खपाणि नीचोऽपि पापवलितोऽपि विनिदन्दितोऽपि ब्रूयात्तवाहमिति यस्तु कलेकवारं तम यच्छसीष निजलोकमिति व्रतं ते तस्मात् त्वमेव शरणं मम शङ्खपाणि वेदेषु धर्मवचनेषु तथागमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गतितस्त्वमेव तस्मात् त्वमेव शरणं मम शङ्खपाणि वन्दे कान्ततनुं प्रशान्तवदनं वन्दे सुचक्रेक्षणं वन्दे मेघनिभं महाम्बुजकरं वन्दे पदालक्तकं वन्दे कोटिरविद्युतिधृतिहरं वन्दे सुवर्णान्वितं वन्दे नीलकलेवरं स्मितहसं वन्दे सदा श्रीहरिं वन्दे श्रोणितटे सुपेतवसनं वन्दे महाकौस्तुभं वन्दे शीर्षपटे सुरम्यमुकुटं वन्दे लसन्मौक्तिकं वन्दे कङ्कणराजितं करयुगे वन्दे तिभूषोज्ज्वलं वन्दे सुन्दरभागभागतिलकं वन्दे सदा श्रीहरिं वन्दे चक्रकरं करे कमलिनं वन्दे गदाधारिणं वन्दे शङ्खधरं शमन्तककरं वन्दे विलासायलं वन्दे सागरकन्यकापतिमणिं वन्दे जगतस्वामिनं वन्दे सत्त्वमयं विहङ्गगमनं वन्दे सदा श्रीहरिं वन्दे विश्वपतिं सुरेश्वरपतिं वन्दे धरित्रीपतिं वन्दे लोकपतिं सुदर्शनपतिं वन्दे मराणां पतिं वन्दे शङ्खपतिं गदावरपतिं वन्दे ग्रहाणां पतिं वन्दे तार्क्ष्यपतिं चतुर्युगपतिं वन्दे सदा श्रीहरिं वन्दे ब्रह्मपतिं महेश्वरपतिं वन्देऽखिलानां पतिं वन्दे शार्ङ्गपतिं विकर्तनपतिं वन्दे प्रजानां पतिं वन्दे यज्ञपतिं च कौस्तुभपतिं वन्दे मुनीनां पतिं वन्दे भक्तपतिं स्वर्णपतिं वन्दे सदा श्रीहरिं वन्दे सर्वगुणेश्वरं सुरवरं वन्दे त्रिलोकेश्वरं वन्दे पापविघातकं रिपुहरं वन्दे शुभायत्तनं वन्दे साधुपतिं चराचरपतिं वन्दे जनानां पतिं वन्दे गोलकधामनाथनिशं वन्दे सदा श्रीहरिं वन्दे श्रीजगदीश्वरं स्थितिधरं वन्दे च धर्मद्रुमं वन्दे दैत्यनिशोधनं कलिहरं वन्दे कृपाकारकं वन्दे कालकरालदण्डदहकं वन्दे सुमुक्तिप्रदं वन्दे सर्वसुखास्पदं सुरगुरुं वन्दे सदा श्रीहरिं वन्दे न्याययशोधिपं दुरितहं वन्दे दयादायकं वन्दे जन्महरं पुनीतिदमनं वन्दे सुकामप्रदं वन्दे भक्तविनोदनं मुनिनुतं वन्दे प्रजारञ्जकं वन्दे स्नाथपतिं दरिद्रनृपतिं वन्दे सदा श्रीहरिं श्रीहरिशरणाष्टकं ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै
रूपे स्तुतेरपि विभासि यतस्त्वमेकस् तस्मात् त्वमेव शरणं मम शङ्खपाणि। नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा संहृष्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम शङ्खपाणि। नोपासिता मदमपास्य मया महान्तस् तीर्थानि चास्तिकधिया नहि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम शङ्खपाणि। दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च परहस्तगतं सदैव तस्मात् त्वमेव शरणं मम शङ्खपाणि। पूर्वं कृतानि दुरितानि मया तु यानि स्मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणं मम शङ्खपाणि। दुःखं जरा जननजं विविधाश्च रोगाः काकश्वसूकरजनिर्निजये च पातः त्वद्विस्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम शङ्खपाणि। नीचोऽपि पापवलितोऽपि विनिदन्दितोऽपि ब्रूयात्तवाहमिति यस्तु कैलेकवारं तं यच्छसीष निजलोकमिति व्रतं ते तस्मात् त्वमेव शरणं मम शङ्खपाणि। वेदेषु धर्मवचनेषु तथागमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गतितस्त्वमेव तस्मात् त्वमेव शरणं मम शङ्खपाणि। वन्दे कान्ततनुं प्रशान्तवदनं वन्दे सुचक्रेक्षणं वन्दे मेघनिभं महाम्बुजकरं वन्दे पदालक्तकं वन्दे कोटिरविद्युतिधृतिहरं वन्दे सुवर्णान्वितं वन्दे नीलकलेवरं स्मितहसं वन्दे सदा श्रीहरिं वन्दे श्रोणितटे सुपेतवसनं वन्दे महाकौस्तुभं वन्दे शीर्षपटे सुरम्यमुकुटं वन्दे लसन्मौक्तिकं वन्दे कंकणराजितं करयुगे वन्दे तिभूषोज्ज्वलं वन्दे सुन्दरभागभागतिलकं वन्दे सदा श्रीहरिं वन्दे चक्रकरं करे कमलिनं वन्दे गदाधारिणं वन्दे शङ्खधरं शमन्तककरं वन्दे विलासायलं वन्दे सागरकन्यकापतिमणिं वन्दे जगतस्वामिनं वन्दे सत्त्वमयं विहङ्गगमनं वन्दे सदा श्रीहरिं वन्दे विश्वपतिं सुरेश्वरपतिं वन्दे धरित्रीपतिं वन्दे लोकपतिं सुदर्शनपतिं वन्दे मराणां पतिं वन्दे शङ्खपतिं गदावरपतिं वन्दे ग्रहाणां पतिं वन्दे तार्क्ष्यपतिं चतुर्युगपतिं वन्दे सदा श्रीहरिं वन्दे ब्रह्मपतिं महेश्वरपतिं वन्देऽखिलानां पतिं वन्दे शार्ङ्गपतिं विकर्तनपतिं वन्दे प्रजानां पतिं वन्दे यज्ञपतिं च कौस्तुभपतिं वन्दे मुनीनां पतिं वन्दे भक्तपतिं स्वार्णपतिं वन्दे सदा श्रीहरिं वन्दे सर्वगुणेश्वरं सुरवरं वन्दे त्रिलोकेश्वरं वन्दे पापविघातकं रिपुहरं वन्दे शुभायत्तनं वन्दे साधुपतिं चराचरपतिं वन्दे जनानां पतिं वन्दे गोलकधामनाथनिशं वन्दे सदा श्रीहरिं वन्दे श्रीजगदीश्वरं स्थितिधरं वन्दे च धर्मद्रुमं वन्दे दैत्यनिशोधनं कलिहरं वन्दे कृपाकारकं
वन्दे कालकरालदण्डदहकं वन्दे सुमुक्तिप्रदं वन्दे सर्वसुखास्पदं सुरगुरुं वन्दे सदा श्रीहरिं वन्दे न्याययशोधिपं दुरितहं वन्दे दयादायकं वन्दे जन्महरं पुनीतिदमनं वन्दे सुकामप्रदं वन्दे भक्तविनोदनं मुनिनुतं वन्दे प्रजारञ्जकं वन्दे स्नाथपतिं दरिद्रनृपतिं वन्दे सदा श्रीहरिं श्रीहरिशरणाष्टकम् ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपे स्तुतेरपि विभासि यतस्त्वमेकस् तस्मात्त्वमेव शरणं मम शङ्खपाणि नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा संहृष्यते न किल कोऽपि सहायको मे तस्मात्त्वमेव शरणं मम शङ्खपाणि नोपासिता मदमपास्य मया महान्तस्तीर्थानि चास्ति कधिया न हि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात्त्वमेव शरणं मम शङ्खपाणि दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च परहस्तगतं सदैव तस्मात्त्वमेव शरणं मम शङ्खपाणि पूर्वं कृतानि दुरितानि मया तु यानि स्मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात्त्वमेव शरणं मम शङ्खपाणि दुःखं जरा जननजं विविधाश्च रोगाः काकश्वसूकरजनिर्निजये च पातः त्वद्विस्मृतेः फलमिदं विततं हि लोके तस्मात्त्वमेव शरणं मम शङ्खपाणि नीचोऽपि पापवलितोऽपि विनिदन्दितोऽपि ब्रूयात्तवाहमिति यस्तु कलेकवारं तम यच्च शीर्ष निजलोकमिति व्रतमते तस्मात्त्वमेव शरणं मम शङ्खपाणि वेदेषु धर्मवचनेषु तथागमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गतितस्त्वमेव तस्मात्त्वमेव शरणं मम शङ्खपाणि।